प्रियांशः छात्राः नमो नमः अलंकारः विरोधः लक्षणम् विरोध अनुपपत्तिश्चेत् गुणाद्रव्यक्रियादिषु अन्वयः गुणाद्रव्यक्रियादिषु चेत् अनुपपत्तिः तर्हि विरोधः अर्थः गुणद्रव्यक्रियाजातिवाचकेषु पदेषु यदि असंगतिः भवेत् तदा विरोधनामकः अलंकारः स्यात्। उदाहरणं आमन्दः चन्दनस्यन्दः स्वच्छन्दं दन्दहीति माम् अन्वयः आमन्दः चन्दनस्यन्दः स्वच्छन्दं माम् दन्दहीति अर्थः घनचन्दनलेपः यथेच्छं माम् विरहिणीं संतापयति। संगतिः उदाहरणे शीतप्रकृतेः चन्दनस्य दाहकत्वेन वर्णनात् प्रथमं तु आपाततः विरोधः प्रतीयते एवं च द्रव्यवाचकचन्द्रस्य दन्दहीति इति क्रियावाचकस्य पदस्य परस्परं विरोधः विद्यते अतः अत्र विरोधनामकः अलङ्कारः ज्ञातव्यः। विरोधाभासः लक्षणम् श्लेषादि भूर विरोधश्चेत् विरोधाभासता मता अन्वयः चेत् श्लेषादि भू विरोधः स्यात् तर्हि विरोधाभासता मता अर्थः यदि श्लेषादिजन्यः परस्परं असंगतिः भवेत् तर्हि विरोधाभासता नामकः अलंकारः स्यात्। उदाहरणम् अप्यन्धकारिणानेन जगदेतत् प्रकाश्यते अन्वयः अंधकारिणा अपि अनेन एतत् जगत् प्रकाश्यते अर्थः तमः प्रकाशकारकेण अपि शिवेन इदं विश्वं प्रकाशितं क्रियते। संगतिः यः स्वयं अंधकारवान् वर्तते स संसारस्य प्रकाशकः कथं स्यात् इति एवम् अत्र विरोधः आभासते। तस्य विरोधस्य परिहारः अंधकः नाम दैत्यविशेषः तस्य अरिः शत्रुः तेन अंधकारिणा शंकरेण इदं विश्वं प्रकाशितं क्रियते एवं प्रकारेण विरोधः परिहृतः। एषः विरोधः श्लेषकारणात् एव उत्थितः पश्चात् निवारितः अतः अत्र विरोधाभासनामकः अलङ्कारः ज्ञातव्यः।